ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಶ್ರೀ ಲಿಂಗ ಪುರಾಣದಲ್ಲಿ ವಾಮದೇವರ ಹಾಗೂ ನಂದೀಶ್ವರ ದೇವರ ಸಂವಾದದ ಪ್ರಸಂಗ ಬರುತ್ತದೆ ಈ ಪ್ರಸಂಗದಲ್ಲಿ ಶ್ರೀ ಶಿವಹೃದಯ ಸ್ತೋತ್ರವು ಬರುತ್ತದೆ ಇದನ್ನು ಏಕೆ ಹೇಳಿದ್ದು ಅಂದರೆ ಇವತ್ತು ಪ್ರದೋಷ ಈ ಪ್ರದೋಷ ಶನಿವಾರದ ದಿನ ಬಂದಿರುವುದರಿಂದ ಈ ಪ್ರದೋಷವನ್ನು ಶನಿ ಪ್ರದೋಷ ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದರೆ ಸರ್ವ ಮಂತ್ರ ಕೇಳಿದ ಫಲ ಸಿಗುತ್ತದೆ ಏಕೆಂದರೆ ಈ ಮಂತ್ರದಲ್ಲಿ ಶ್ರೀ ಶಿವದೇವರನ್ನು ಸರ್ವ ಮಂತ್ರ ರೂಪ ಎಂದು ಕರೆಯಲಾಗಿದೆ ಆಧ್ಯಾತ್ಮಿಕ ಜ್ಞಾನ ವೃದ್ಧಿಯಾಗುತ್ತದೆ ಅಪಾರ ಸಂಪತ್ತು ದೊರೆಯುತ್ತದೆ ನಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಮತ್ತು ಪಾಪಕರ್ಮಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಆಧ್ಯಾತ್ಮ ಎಂದರೇನು ಎಂದು ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ಅಕ್ಷರಂ ಬ್ರಹ್ಮ ಪರಮಂ ಸ್ವಭಾವೋಧ್ಯಾತ್ಮ ಮುಚ್ಚತೆ ಭೂತ ಭಾವೋದ್ಭವಕರೋ ವಿಸರ್ಗ ಕರ್ಮ ಸಂಜಿತ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಭಗವಂತನು ಅಂದದ್ದು ಅಕ್ಷರವೆಂದರೆ ಎಂದೂ ನಾಶ ಹೊಂದದ ಶ್ರೇಷ್ಠ ತತ್ವವೇ ಬ್ರಹ್ಮವು ಸ್ವಭಾವವೆಂದರೆ ಅಕ್ಷರ ಬ್ರಹ್ಮನ ಪ್ರತ್ಯೇಕ ದೇಹದಲ್ಲಿಯ ಅಂಶವಾದ ಜೀವವು ಆಧ್ಯಾತ್ಮವು ಎನಿಸುತ್ತದೆ ಭೂತಭಾವಗಳ ಉತ್ಪತ್ತಿಯನ್ನುಂಟು ಮಾಡುವ ವಿಸರ್ಗವು ಕರ್ಮವೆನಿಸುತ್ತದೆ ಎಂದು ಭಕ್ತರೆ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಓಂ ಶ್ರೀ ಶಿವದೇವರೇ ಕಾಪಾಡಿ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಸರ್ವ ಮಂತ್ರ ನಿರಂತರಂ शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मा पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् गुरु पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् मां पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पायानिरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे सर्वमन्त्रस्वरूपश्च शिवः पाया निरन्तरम् शिवस्य पीठम् माम् पातु गुरुपीठस्य दक्षिणे